तावादीयं प्रशोधी समये तुवार सौरम यथा अयुक्क्तनिशोषणं फलम ईशयाज संवत्सरी एकस्य अविनगरप्रभादभरणक्लेशस्यस्य आर्क्षमो दादो दुष्करतमत्नो विदनीयत्पसि चनन्ते तं अभिदानवरा काप्ने चमोत्स्व करुणान्द्रे प्रसीद मम

शोणं प्रभुं सोमलावणं सम्पानिस्फुरन् पञ्चलेषुजामं प्राणप्रियं नौमि पिनागमाणे कोणत्रयस्थं कुलदैवतं नमः मे नारायणा देवी नारायण लक्ष्मीनारायणद्रे नारायण ॐ श्रीमहादेव्यै नमः

ॐ सिन्धूरारुणविग्रहां प्रनयनां माणिक्यमौलीस्फुरत् तारानायकशेखरां स्मिदमुखीम् आवीनवक्षोरुहं पाणिभ्यामलिपूर्णरत्नचषकं रक्तोल्फलं बिभ्रतीं सौम्यां रत्नगस्थरक्तचरणां ध्यायेत्परामम्पिकां ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मपत्राय दाक्षिम् हेमाभा पीतवस्त्रां कलकलितलसल् पराङ्गीं सर्वालङ्कारयुक्तां सदतमभेदां भक्तनं प्राप्वानी श्रीविद्यां शान्तमूर्तिः सकलसुजनुदां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेवनामणिगजुम्बिकस्तूरिगां समन्दहसिदेच्छनां सशलचापवाशाङ्कुशाम् अशेषजिनमोहिनीं मरुणमल्यभूषां पराम् यदा पुष्पपाशुराम् च पवभू स्मरेदप्विकां अरुणा करुणातरङ्गीदाचित्रदाभाश द्वश पुष्पवानजाभां अनिमादि विजावदामयो हि अपविद्धे विภาवे भवानी ॐ श्री महादेवि तव मे नारायणा देवी